चेतसि अम्बुजलोचनो यदुपतिः खेलति अलम राधया तं वै वेङ्कटरामदेशिकवरं सर्वात्मनाहं भजे भगवन्नाम बोधेन्द्र श्रीधराद्रियात्मविग्रहं श्रीमद्वेङ्कटरामाख्यदेशिकेन्द्रमुपास्महे प्रह्लादनारद पराशर पुण्डलीक व्यासाम्बरीरसगोलवनकपेत्पदाख्यान् उपाङ्गदाख्यान् विविधानि पुण्यानिमान् परमभागवतान् परामि नमः परमकल्याण नमस्ते विश्वसूनवे वासुदेवाय शान्ताय दूनांपतये नमः सदा सर्वेष्टदं जन्तोऽहं सर्वारिष्टनिवारकं श्रीराम नाम जयतु श्रेयो हेतुशिखामणिः निरवधि करुणाद्रैः निगृता शेषदोषैः अमृतरसचराणामन्तरङ्गैः अपाङ्गैः अगम् अखिलमपास्यन् अस्य डिम्बस्य शम्भुः सकलभयनिवृत्तिं साम्बमूर्तिं विदत्ताम् अम्मः संहरदखिलं सकृते उदयादेव सकललोकस्य तरणिरिव तीरजालं जयति जगन्मङ्गलं हरे नाम नामैव मम जीवनं कलो नास्तेव गतिः अन्यतः तृप्तलज्जां योगिते वन्दामो निरन्तरं पुनकोऽपि अमायुषो लभते मामकं पदं विष्णुमार्गान्त्यवृत्तिं जननन्त्य विशेषतः ब्राह्मणजातीनां कर्तव्यं नित्यकर्मोदः कालक्षेपो न कर्तव्यः क्षीणायुं क्षणे क्षणे यमस्य करुणानास्ति कर्तव्यं हरिकीर्तनं नागं वदामि वैकुण्ठेन योगी हृदयेनो मद्भक्ता यत्र गायन्ति तत्र दृष्टामि नारदाः कल्पयन्तानां भावत्रयोदिवीराणां विधिक्रियाविहीनानां इदं गोविन्दकीर्तनं मालोक्य सर्वदात्तानि विचारणप्रप्रमः इदमेकं दुरित्पन्नं देयो नारायणस्तदा नमोऽस्तुनन्दाय सकस्रमूर्तये सकस्रपादाक्षिरोर्भागवे सकस्रनाम्ने पुरुषायताप्तदे सहस्रकोटिपदारिणे नमः यायन् यजन् कृतेन यज्ञैः त्रेतायां द्वापरेक्षयन् यदाप्नोति तदाप्नोति कलौ संकीर्तकेशवं नाम्नोऽस्ति यावते शक्तिः पापनिर्हरणे हरेः तावत् कर्तुं न शक्नोति पातकं पातकी जनः हरिः हरति पापानि दुष्टिचित्तैः अपि स्थितः अनिच्छया अपि संस्कृतः दहत्येव हि पापकः